श्री उमामहेश्वराभ्यो नमः। ॐ नमः शम्भवे च महाभवे च स्वाहा। ॐ नमः शङ्कराय च मयस्कराय च स्वाहा। ॐ नमः शिवाय च शिवतराय च स्वाहा। ॐ शिव शिव उत्तिष्ठन्तु भूतपिशाचः सर्वे तु भूमिवारकः एते सुमविरोधेन ब्रह्मकर्मसमारभे। ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ आपज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वरः। ॐ आगमार्तान्तु देवानां गमनार्तान्तु रक्षसां कुरु घण्टारवं देव इति घण्टानादं कृतमः सदां हरः ॐ।